हरि ओम। अथ श्रीमद्भागवते महापुराणे सप्तमस्कन्धे सप्तमोऽध्यायः। श्रीनारद उवाच एवं दैत्यसुतैः पृष्टो महाभागवतोऽसुरः उवाच तान् स्मयमानः स्मरन् मदनुभाषितम्। प्रह्लाद उवाच पितरे प्रस्थिते स्माकं तपसे मन्दराचलम् युद्धोद्यमं परं चक्रुर्विबुधा दानवान् प्रति पिपीलिकैरहिरिव दिष्ट्यालोकोपतापनः पापेन पापो भक्षीति वादिनो वासवादयः तेषामतिबलोद्योगं निशाम्यासुरयूथपाः वध्यमानासुरैर्भीता दद्रुः सर्वतो दिशम्। कलत्रपुत्रवित्ताप्तान् गृहान् पशुपरिच्छदान् नावेक्षमाणास्त्वरिताः सर्वे प्राणपरिप्सवाः व्यलुम्पन् राजशिबिरम् अमराजयकाङ्क्षिणः इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत् नीयमानां भयोद्विग्नां रुदतीं कुररीमिव यदृच्छया गतस्तत्र देवर्षिर्ददृशे पथि प्राहमैनां सुरपते नेतुमर्हस्य नागसम् मुञ्च मुञ्च महाभाग सतीं परपरिग्रहम्। इन्द्र उवाच आस्ते स्यात् जठरे वीर्यम् अविषह्यं सुरद्विषा अस्य तां यावत् प्रसवं मोक्ष्येऽर्थपदवीं गतः। नारद उवाच अयं निष्किल्बिषः साक्षान् महाभागवतो महान् त्वया न प्राप्स्यते संस्थाम् अनन्तानुचरो बली। इत्युक्तस्तां विहायेन्द्रो देवर्षेर्मानयन् वचः अनन्तप्रियभक्त्यैनां परिक्रम्य दिवं ययौ ततो नो मातरं ऋषिः समानीय निजाश्रमम् आश्वास्ये होष्यतां वत्से यावत्ते भर्तुरागमः। कलत्रपुत्रवित्ताप्तान् गृहान् पशुपरिच्छदान् नावेक्षमाणास्त्वरिताः सर्वे प्राणपरिप्सवाः ऋषिं पर्यचरत् तत्र भक्त्या परमया सती अंतर्वत्नी स्वगर्भस्य क्षेमायेच्छा प्रसूते ऋषिः कारुणिकस्तस्याः प्रादाद् उभयमीश्वरः धर्मस्य तत्त्वं ज्ञानं च मामप्युद्दिश्य निर्मलम् तत्तु कालस्य दीर्घत्वात् स्त्रीत्वान् मातुस्थिरो ददे ऋषेणानुगृहीतं मां नाधुनाप्यजहात् स्मृतिः भवतामपि भूयान्मे यदि श्रद्धदते वचः वैशारदी धीः श्रद्धातः स्त्रीबालानां च मे यथा जन्माद्याः षडिमे भावा दृष्टा देहस्य नात्मनः फलानामिव वृक्षस्य कालेनेश्वरमूर्तिना आत्मा नित्यो व्ययः शुद्ध एकक्षेत्रज्ञ आश्रयः अविक्रियस्वदृग्हेतुर्व्यापको संगह्यनावृतः एतैर्द्वादशभिर्विद्वान् आत्मनो लक्षणैः परैः अहं ममेत्य सद्भावं देहादौ मोहजं त्यजेत् स्वर्णं यथा ग्रावसु हेमकाराः
क्षेत्रेषु योगैस्तदभिज्ञयाप्नुयात् क्षेत्रेषु देहेषु तथात्मयोगैरध्यात्मविद् ब्रह्मगतिं लभेत। अष्टौ प्रकृतयः प्रोक्तास्त्रय एव हि तद्गुणाः विकाराः षोडशाचार्यैः पुमानेकः समन्वयात्। देहस्तु सर्वसङ्घातो जगत्तस्थूरिति द्विधा। देहस्तु सर्वसङ्घातो जगत्तस्थूरिति द्विधा। अत्रैव मृग्यः पुरुषो नेति नेत्येत्यतत्यजन्। अन्वयव्यतिरेकेण विवेकेनोशतात्मना सर्गस्थानसवाम्नायैर्विमृशद्भेरसत्वरैः। बुद्धेर्जागरणं स्वप्नः सुषुप्तिरिति वृत्तयः तायेनैवानुभूयन्ते सोऽध्यक्षः पुरुषः परः। एभिस्त्रिवर्णैर्पर्यस्तैर्बुद्धिभेदैः क्रियोद्भवैः स्वरूपमात्मनो बुध्येत् गन्धैर्वायुमिवान्वयात्। एतद्वारो हि संसारो गुणकर्म निबन्धनः अज्ञानमूलो पार्थोऽपि पुंसस्वप्न इवेश्यते। तस्माद् भवद्भिः कर्तव्यं कर्मणां त्रिगुणात्मनां बीजनिर्हरणं योगः प्रवाहोपरमो धियः। तत्रोपायसहस्राणामामयं भगवतोदितः यदीश्वरे भगवति यथा यैरञ्जसा रतिः। गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च संगेन साधुभक्तानाम् ईश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहध्यानात् तल्लिङ्गे क्षार्हणादिभिः। हरिः सर्वेषु भूतेषु भवानास्त ईश्वरः इति भूतानि मनसा कामैस्तैः साधु मानयेत्। एवं निर्जितषड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवति यया संलभते रतिम्। निशम्य कर्माणि गुणानतुल्यान् वीर्याणि लीलातनुभिकृतानि यदाति हर्षोत्पुलकाश्रु गद्गदं प्रोत्कण्ठ उद्गायति रौति नृत्यति। यदा ग्रहग्रस्तैव क्वचिदसत् त्याक्रन्दते ध्यायति वन्दते जनं मुहुश्वसन् भक्ति हरे जगत्पते नारायणेत्यात्मगतिर्गतत्रपः। तदा पुमान् मुक्तसमस्तबन्धनस्तद्भावभावानुकृताशयाकृतिः निर्दग्धबीजानुशयो महीयसा भक्तिप्रयोगेण समेत्यधोक्षजम्। अधोक्षजालम्बमिहाशुभात्मनः शरीरिणः संसृतिचक्रशातलम् तद्ब्रह्मनिर्वाणसुखं विदुर्बुधास् ततो भजध्वं हृदीश्वरम्। कोटिप्रयासो सुरबालका हरेरुपासने स्वे हृदि छिद्रवत्सतः स्वस्यात्मनः सख्युरशेषदेहिनां सामान्यतः किं विषयोपपादनैः। रायः कलत्रं पशवसुतादयो गृहामही कुञ्जरकोशभूतयः सर्वेऽर्थकामाक्षणभङ्गुरायुषा कुर्वन्ति मर्त्यस्य कियत्प्रियं चलाः। एवं हि लोकाः क्रतुभिः कृतामि क्षैष्णवः सातिशयान् निर्मलाः। तस्माददृष्टा श्रुतदूषणं परं भक्त्यैकैशं भजतात्मलब्धये। यदर्थ इह कर्माणि
विद्वन्मान्यसकृन्नरः करोत्यतो विपर्यास ममोघं विन्दते फलम् सुखाय दुःखमोक्षाय संकल्प इह कर्मिणः सदाप्नोति हया दुःखं मनिहाया सुखावृतः कामान् कामयते काम्यैर् यदर्थमिह पुरुषः स वै देहस्तु पारक्यो भङ्गुरो याप्युपैति च किमु व्यवहितापत्य दारागारधनादयः राज्यं कोश गजामात्य भृत्याप्ता ममतास्पदाः किमेतैरात्मनस्तुच्छैः सह देहेन नश्वरैः अनर्थैरर्थसङ्काशैर्नित्यानन्दरसोदधेः निरूप्यतामिह स्वार्था कियान् देहभृतोऽसुराः निषेकादिष्वस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देहि देहेनात्मानुवर्तिना कर्मभिस्तनुते देहम् उभयं त्वविवेकतः तस्मादर्थाश्च कामाश्च धर्माश्च यदपाश्रयाः भजतानिहयात्मानम् अनिहं हरिमीश्वरं सर्वेषामपि भूतानां हरिरात्मेश्वरप्रियः भूतैर्महद्भिः स्वकृतैः कृतानां जीवसंज्ञितः देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन् मुकुन्दचरणं स्वस्तिमान् स्याद् यथा वयम् नालं द्विजत्वं देवत्वं ऋषित्वं वासुरात्मजाः प्रीणनाय मुकुन्दस्य न वृत्तं न बहुज्ञता न दानं न तपो नेज्या न शौचं न व्रतानि च प्रीयते मलया भक्त्या हरिरन्यद्विडम्बनम् ततौ हरौ भगवती भक्तिं कुरुत दानवाः आत्मौपम्येन सर्वत्र सर्वभूतात्मनीश्वरे दैतेया यक्षरक्षांसि स्त्रियः शूद्रा व्रजौकसः खगा मृगाः पापजीवाः सन्ति यच्युततां गताः एतावानेव लोकेऽस्मिन् पुंसः स्वार्थः परस्मृतः एकान्त भक्तिर्गोविन्दे यत्सर्वत्र तदीक्षणम् हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते दैत्यानुशासनं नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।